ॐ भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गै सुष्ठुवागुंसस्तनूभिर्व्यशेम देवहितं जदायुः। हरिः ओम्। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। हरि ओम्। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं धर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अव त्वं माम् अव वक्तारम् अव श्रोतारम् अव दातारम् अव धातारम् अवानुजानमव शिष्यम् अव पश्चात्तात् अव पुरस्तात् अव उत्तरात्तात् अव दक्षिणात्तात् अव चोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वमानन्दमयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्प्रधाने त्वं गुणत्रयातीतः त्वं वस्त्रात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन तुलसीदां तारेण रुद्धम् एतत्तव मनस्वरूपम् लकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दुरुत्तररूपम् नादासन्धानम् संहिता सन्धे सैषा गणेश विद्या गणकर्षे निश्चित गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमाङ्कुशधारिणं हृदं च वरदं वस्ते बिभ्राणामोषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टात् प्रकृतेः पुरस्तात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। ॐ गणपतये नमः। ॐ गणपतये नमः। ॐ गणपतये नमः। ॐ विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणे निलां भगवतीं अतुलां तेजसा प्रभो ब्रह्मोवाच त्वं स्वाहा त्वं सदा त्वमेव सत्तारा सुरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिताय अर्धमात्रा स्थिता नित्या ज्ञानोच्चार्या विशेषतः तमेव सन्ध्या सावित्री त्वं देवी जननी परा। त्वयि तद्धार्यते विश्वं त्वयि तद्व्रजते जगत् त्वयि तत्पायते देवी त्वमश्यन्ते च सर्वदा विशिष्टसृष्टिरूपातं स्थितोपाजपालने तान्त्रतिरूपान्ते जगदोष जगन्मये महाविद्या महामाया महामेधा महाश्रुते महामोहा च भवति महादेवी महासुरे जगर्दिष्त्वं च सर्वस्य गुणत्रय विभावने कालरात्रिर्महारात्रि मोहरातिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं हि त्वं बौद्धिर्बौद्धलक्षणा लज्जा पुष्टे तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च खड्गने शूलिने घोरा गदने चक्रिणे तथा शङ्करे चापने बाला भुषुण्डे परिगायुधा सौम्या सौम्यतरा शेषा सौम्यगस्तुन्दरे परापराणां परमा त्वमेव परमेश्वरे किञ्चित्त्वसिद्धस्तो सदसत्त्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं स्तूयसे तदा यया त्वया जगत् सृष्टा जगदपात्यति योजना शोभनिद्रावशं नेतः कष्टां महेश्वरा विष्णो शरीरग्रहण मामेशान एव च कारितास्ते यतो तस्तां कस्तोतुं शक्तिमान् भवेत् तमित्थं प्रभावैः स्वर्गारेर्देवि संसदा मोहितो दुरादर्शा वसुरो मधुकैटभो प्रबोधं च जगत्स्वामिं लघु बोधश्च केदामश्च हन्मेतो महाशुरो। भगवत्यै नमः दुर्गादेव्यै नमो नमः। महाभिषेकस्नानं समर्पयामि। अमृताभिषेकमस्तु अमृताभिषेकमस्तु अस्तु। अमृताभिषेकः। अम्बे माते की जय। सुपारी में ओम श्रेष्ठ दे लक्ष्मी भोरा।